शन्नो मित्रः संवरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्भक्तारमवतु अवतु माम् अवतु भक्तारम्। ओम शांति शांति शांति। ओम नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदाय कर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। ओम नमो भगवते वैवस्वताय मृत्यवे ब्रह्म विद्याचार्याय नचिकेतसे च। उच्चारण करना द्वारम मंत्राणाम। ऋतं पिबन्तौ सुकृतस्य लोके ऋतं पिबन्तौ सुकृतस्य लोके गुहां प्रविष्टौ परमे परार्थे गुहां प्रविष्टौ परमे परार्थे छाया तपो ब्रह्मविदो वदन्ति छाया तपो ब्रह्मविदो वदन्ति पञ्चाग्नयो ये च तृणाचिकेताः पञ्चाग्नयो ये च तृणाचिकेताः यस्येतुरीजानानाम् अक्षरं ब्रह्म यत्परम् अभयं तितिर्षतां पारम् अभयं तितिर्षतां पारम् नाचिकेतं शकेमहि नाचिकेतं शकेमहि आत्मानं रथिनं विद्धि शरीरं रथमेव तु बुद्धिं तु सारथिं विद्धि मनः प्रग्रहमेव च
इन्द्रियाणि हयानाहुः इन्द्रियाणि नाहु हयानाहुः विषयांस्तेषु गोचरान् विषयांस्तेषु गोचरान् आत्मेन्द्रियमनोयुक्तम् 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 भोक्तेत्याहुर्मनीषिणः भोक्तेत्याहुर्मनीषिणः यस्त्वविज्ञानवान् भवति यस्तु यस्त्वविज्ञानवान् विज्ञानवान् भवति भवति अयुक्तेन मनसा सदा अयुक्तेन अयुक्तेन मनसा मनसा सदा सदा तस्येन्द्रियाण्यवश्यानि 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 दुष्टाश्वा इव सारथेः दुष्टाश्वा इव इव सारथेः सारथेः यस्तु विज्ञानवान् भवति यस्तु यस्तु विज्ञानवान् भवति विज्ञानवान् भवति युक्तेन मनसा सदा युक्तेन मनसा मनसा सदा तस्येन्द्रियाणि वश्यानि तस्येन्द्रियाणि वश्यानि तदश्वा इव सारथेः तदश्वा इव सारथेः अत्र माता श्रुतिः देहः अयं देहः साधनमस्ति साध्यानि बहुविधानि भवितुमर्हन्ति यः संसारस्य सुखं साधयितुम् इच्छति तत्सुखं साधयितुमपि साधनं देहः एव अस्ति यः इहलोकं विहाय परलोकसुखं प्राप्तुम् इच्छति तत्प्राप्तिनिमित्तमपि साधनं देहः एव अस्ति यः जगत् संसारः अयं बन्धनकारकः अस्ति बन्धनकर्तृकमस्ति जगत् सुख दुःख कारणमस्ति बन्धनात् मुक्तिमिच्छति तर्हि मुक्तिनिमित्तमपि बंधन मुक्ति हेतोः अपि साधनम् अयं देहः एव अस्ति इदं शरीरम् एव अस्ति एवं चेत् देहः केन प्रकारेण साधनं भवति तदर्थं किञ्चित् स्पष्टतया सरलतया अवगमनाय माता श्रुतिः उपनिषद माता आचार्य यमराज मुखेन सूचयन्ती अस्ति एकस्य रथस्य उदाहरणं दत्वा रथदृष्टान्तेन यथा अस्माकं पुरतः रथः अस्ति व्हीकल तस्य एकैकम् अंगम् अधिकृत्य विचारं कुर्मः चेत् यदि अंगानि सर्वाणि समीचीनानि सन्ति इत्युक्ते वर्तमानस्य रथः इत्युक्ते कार्यानम् इति वर्तमानकालस्य रथः अस्ति तत्र चक्राणि सन्ति प्राचीनरथ उदाहरणं स्वीक्रियते चेत् तत्र अश्वाः भवन्ति स्म परन्तु यथा अश्वानाम् उपरि नियन्त्रणम् आवश्यकं भवति
अथवा कारयानस्य चक्राणाम् उपरि अपि नियन्त्रणम् आवश्यकं भवति। सर्वेषाम् अनुभवः अस्ति, आदौ यदा प्रशिक्षणार्थं ते गच्छन्ति, अतः पादयोः सञ्चालनं नियन्त्रणे नास्ति, मनः कुत्रचित् बुद्धिः अन्यदृष्ट्या भवति, तस्मात् का स्थितिः भवति इत्युक्ते यानं कुत्रचित् गत्वा घट्टनं करोति, दुर्घटना भवति। अतः नियन्त्रणम् आवश्यकं भवति। नियन्त्रणमपि कदाचित् मन्दगत्या नियन्त्रणं कर्तुं शक्नोति, गतिः किञ्चित् अधिका अभवत्, नियन्त्रणं नास्ति। सामान्य उदाहरणद्वारा अत्र श्रुतिः तदेव सूचयति, यत्किमपि साध्यमस्ति, यत्किमपि प्राप्तुम् इच्छति, तदर्थम् अस्माकम् एतत् कार्यकरणसङ्घातम् अस्ति। कार्यकरणसङ्घातम् इत्युक्ते साधनानां कश्चन समूहः, संघः द्वारा एव कार्यं सुष्ठु भवेत्, समीचीनं भवेत्, अन्यथा कार्यं न सेत्स्यति इत्यर्थः। अतः एकैकं मंत्रम् अधिकृत्य एकैकम् अपि कारणं स्वीकृत्य कथं महत्त्वं किम् इति सर्वं पूर्वम् अस्माभिः दृष्टं। पूर्वमन्त्रद्वारा उक्तं, यस्तु विज्ञानवान् भवति युक्तेन मनसा सदा तस्य इन्द्रियाणि वश्यानि सदश्वाः इव सारथेः। तथा सारथेः अश्वाः सदश्वाः भवन्ति, अर्थात् शमदमयुक्ताः। समदमयुक्ताः अश्वाः इत्युक्ते दमयुक्ताः अश्वाः शमदमयुक्तानि इन्द्रियाणि इत्यर्थः। एवं इन्द्रियाणि यदि शमदमयुक्तानि सन्ति, तस्य तात्पर्यमस्ति बुद्धिः समीचीनतया वर्तते इत्युक्ते विवेकवती बुद्धिः अस्ति। विवेकवती बुद्धिः अस्ति, बुद्धेः नियन्त्रणे इन्द्रियाणि सन्ति, अतः इन्द्रियाणां विषयान् स्वीकर्तुं सम्यक् गतिः भविष्यति, अन्यथा असम्यक् गतिः भविष्यति। अतः सारथिः कीदृशः भवेत्, विज्ञानवान् भवेत् इत्यादि रीत्या अग्रे एतत् सर्वं सूचितम्। इदानीं पुनः विषयस्य महत्त्वं दर्शयितुम् इच्छति। यतो हि साधनं यावत् शुद्धं समीचीनं तावत् एव साध्यस्य गतिः भवति, साध्यस्य प्राप्तिः भवति। यदि साधनं समीचीनं नास्ति, अग्रे गत्वा स्थगितं भवति, साध्यं साधयितुं न शक्यते। कारणं यत् किमपि भवतु, देहे भवतु, अर्थात यदि देहे ज्वरः अस्ति, देहस्य अस्वास्थ्यमस्ति, चिन्तनं कर्तुं न शक्यते, पठनं कर्तुं न शक्यते, विचारं कर्तुं न शक्नुमः। यदि किंचन इन्द्रियमपि असमीचीनम्, अस्वस्थमस्ति, असुखमस्ति, तदानीमपि कष्टम्।
तत्कार्यं कर्तुम् असामर्थ्यम् अनुभवामः वयम्। यदि मनः उद्विग्नम् अस्ति, इन्द्रियाणि देहः यावदपि सम्यक् भवतु कार्यं कर्तुं न शक्यते। यदि बुद्धिः विवेकवती नास्ति, विक्षिप्ता अस्ति, तदानीमपि सा समस्या। अतः एतेषाम् अत्यन्तं महत्वपूर्णं योगदानम् अस्ति लक्ष्य सिद्धि निमित्तम्। तत्रापि पुनः यदि लक्ष्यम् आत्मकल्याणस्य अस्ति, मोक्ष प्राप्ति निमित्तम् अस्ति, तर्हि तत्र तु इतोपि अधिकम् अवधानम् आवश्यकं भवति। एतदर्थं पुनः एतम् अंशं सूचयितुं श्रुतिः प्रयतते। यदि रथस्य सारथिः अविवेकी अस्ति, अविज्ञानवान् भवति, तर्हि रथे उपविष्टः रथस्वामी किम् अभिलक्षितं प्राप्तुं शक्नोति? नैव शक्नोति, न शक्यते प्राप्तुम्। अतः एकमेव अंशमत्र निर्दिशति श्रुतिः अग्रिममन्त्रद्वारा। अग्रिममन्त्रस्य उच्चारणं कुर्मः। यस्त्वविज्ञानवान् भवति यस्त्वविज्ञानवान् भवति अमनस्कः सदा शुचिः मनस्तः सदा शुचिः न स तत्पदमाप्नोति न स पदमाप्नोति संसारं चाधिगच्छति संसारं चाधिगच्छति यस्त्वविज्ञानवान् भवति अमनस्कः सदा शुचिः न स तत्पदमाप्नोति संसारं चाधिगच्छति यः तु अविज्ञानवान् भवति अमनस्कः सदा अशुचिः न सः तत्पदम् आप्नोति संसारं च अधिगच्छति इति पदच्छेदः। अन्वयः अपि सरलः एव अस्ति। यः तु अविज्ञानवान् अमनस्कः सदा अशुचिः भवति सः तत्पदं न आप्नोति संसारं च अधिगच्छति इति अन्वयः। यः अर्थात् इदानीम् एतस्मिन् प्रकरणे रथारूढ़ः यः स्वामी अस्ति, तस्य रथसञ्चालनाय ये विद्यमानाः सन्ति तेषां सर्वेषां विषये एव उच्यते। अतः यः इति कथनस्य तात्पर्यमस्ति यः अर्थात् रथस्वामी रथारोही। यदि रथं स्वीकुर्मः तर्हि रथारोही, यदि देहं स्वीकुर्मः तर्हि यदि रथं स्वीकुर्मः तर्हि रथारोही, कार्यानं स्वीकुर्मः चेत् कार्यानस्य स्वामी उपविष्टः अस्ति सः। यदि देहं स्वीकुर्मः देहः एव रथः अस्ति इति तर्हि कः भवेत्? शरीरस्थः देहि भवान् भवती अहम्। अवगतम्? एतस्मिन् देहे विद्यमानः
भवान भवती अहम इत्युक्ते आत्मा इति। अत्र चर्चा कस्य विषये प्रचलन्ती अस्ति? अस्माकं विषये अस्ति। अन्यः कश्चन इति अस्माकं मनसि न स्थापनीयः। न चेत् वयं किं चिन्तयामः? यः रथे उपविष्टः अस्ति इत्युक्ते लाइक दैट एकं कार्यानं, तस्मिन् कार्याने तस्य कार्यानस्य स्वामी उपविष्टः अस्ति, तस्य कार्यानस्य ड्राइवर अस्ति, तस्य कार्यानस्य अन्यानि सर्वाणि उपकरणानि सन्ति, टायर इत्यादिकं सर्वम्। अतः सः यदि सम्यक् नास्ति तर्हि किं भविष्यति? सः स्थानं न प्राप्स्यति इति कः चिन्तयति? इति भवान् चिन्तयति अथवा अहं चिन्तयामि। तेन किं भविष्यति? अहं कुत्र उपविष्टः अस्मि? अहं तु अत्र उपविष्टः अस्मि। अहम् अत्र उपविष्टः अस्मि चेत् किं तस्य तात्पर्यम्? अर्थात् अहमेव अत्र यः इति पदेन अहमेव इति सूच्यते। स्पष्टम्? अर्थः स्पष्टः अस्ति। यः तु अर्थात् यः रथस्वामी, यः अहम्, रथारोही इत्यर्थः। अविज्ञानवान्। अविज्ञानवान् इत्युक्ते अविवेकी। अविवेकी इत्युक्ते विवेकरहितः सारथिः इत्यर्थः। अमनस्कः। अमनस्कः इत्युक्ते यस्य मनसि नियन्त्रणं नास्ति, अथवा तस्मिन् कार्ये यस्य मनः न तिष्ठति, लग्नं न भवति, न लगति इत्यर्थः। तादृशं मनः यस्य अस्ति सः भवति अमनस्कः। अर्थात् नास्ति मनः यस्य सः। नास्ति मनः इत्युक्ते नास्ति बुद्ध्या सह आत्मकार्ये मनः यस्य सः अमनस्कः। यदा वयं कमपि सूचयामः, सः सम्यक् अवधानपूर्वकं न शृणोति, तदा वयं तं किं वदामः? भवतः मनः अत्र नास्ति। भवतः मनः अत्र नास्ति इत्युक्ते भवान् इदानीं कीदृशः अस्ति? अमनस्कः। तथैव अत्रापि अमनस्कः इत्युक्ते तादृशस्य रथस्वामिनः यस्य मनः तस्य नियन्त्रणे नास्ति, सः उच्यते अमनस्कः। अर्थात् नियन्त्रण विहीन मनः, नियंत्रण रहित मनः यस्य। सदा। सदा इत्युक्ते सर्वदा। अशुचिः। अशुचिः इत्युक्ते अपावित्रम्, अपवित्रता। यस्मिन् अस्ति सः इत्युक्ते अपवित्रः। अशुचिः अत्र बहुव्रीहि समासेन नास्ति शुचिता पावित्र्यं यस्मिन् सः अशुचिः। अर्थात एतादृशः सारथी कीदृशः अस्ति? अशुचिः अस्ति, अपवित्रः अस्ति इति। अशुचिः अपवित्रः मलदोषयुक्तमनाः इत्यर्थः। अर्थात तस्य मनसि विक्षिप्तता अस्ति, दोषाः सन्ति, रागद्वेषादयः सन्ति। तादृशं मनयुक्तम् एषः इत्यर्थः। इति अशुचिः। भवति इत्युक्ते
वर्तते। सः सः इत्युक्ते सः रथी रथारूढः तस्मिन् रथे यः उपविष्टः अस्ति सः। तत्पदम् तत्पदम् इत्युक्ते यत् पदं सः प्राप्तुमिच्छति। पूर्वं यत् आत्मपदं प्राप्तुमिच्छति इति उक्तम् अथवा विष्णुपदं प्राप्नोति इति यदुच्यते तद् अग्रे यत् उच्यते तत्पदं तत्पदं सः न आपनोति इत्युक्ते न प्राप्नोति। आपनोति प्राप्नोति न आपनोति न प्राप्नोति। तावदेव न संसारं च अधिगच्छति। तस्य गतिः कीदृशी भवति? संसारं प्राप्नोति अर्थात विष्णुपदं तु न प्राप्नोति, आत्मपदं तु न प्राप्नोति, मोक्षं तु न प्राप्नोति, परम बंधनं प्राप्नोति, संसारं प्राप्नोति। संसारगतिः तस्य भवति इत्यर्थः। इति सामान्यार्थः प्रतिपदन्तः। तात्पर्यं तस्य इदानीं भाष्यं पश्यामः। यस्त्वविज्ञानवान् भवति अमनस्कः अप्रगृहीतमनस्कः मनस्कः अप्रगीतमनस्कः सः सः ततः एव अशुचिः सदैव सदैव न सह रथी तत्पूर्वोक्तम् अक्षरम् यत् परम पदम आपनोति तेन सारथिना परम पदम आपनोति तेन सारथिना न केवलं कैवल्यं न आपनोति न केवलं कैवल्यं न आपनोति संसारं च संसारं च जन्म मरण लक्षणम् अधिगच्छति। यः तु अविज्ञानवान् भवति। यः यः इत्युक्ते यः अविज्ञानवान् इति पदस्य चिन्तनं करोति चेत् यः इति पदस्य अर्थः स्पष्टः भविष्यति। अविज्ञानवान् अर्थात विज्ञानम्। विज्ञानम् इत्युक्ते विशेष ज्ञानम्। यस्य विशेष ज्ञानम् नास्ति सः इत्युक्ते सः कः इति? सः जीवः अहम् इति। यदि अहम् अविज्ञानवान् अस्मि इत्यर्थः। अविज्ञानवान् अस्मि इत्युक्ते विज्ञानस्य सम्बन्धः ज्ञानस्य सम्बन्धः अज्ञानस्य सम्बन्धः केन सह भवति इत्युक्ते कया सह भवति? बुद्ध्या सह भवति। अतः ज्ञानं विज्ञानम् अज्ञानं मोहः एतत् सर्वं बुद्ध्या सह संयुज्यते। मोहः बुद्ध्या सह अविवेकेन सह संबंधं प्राप्य मनसा सह संयुज्यते। अतः मनः मुग्धं भवति, मोहितं भवति। किमर्थं मनः मुग्धं भवति, मोहितं भवति? मनः किं योग्यम् अयोग्यम् इति चिन्तयितुं न शक्नोति। तस्य कारणमस्ति बुद्धिः विवेकपूर्वकं व्यवहारं कर्तुं न शक्नोति, विचारं कर्तुं न शक्नोति। तस्मात् मनसः सा स्थितिः भवति। अतः विज्ञानवान् इत्युक्ते विज्ञानम् अस्य अस्ति इति
विज्ञानवान् विज्ञानयुक्तः वतुक प्रत्ययः अस्ति विज्ञानयुक्तः इत्यर्थः विज्ञानयुक्तः कः अहम् इति तात्पर्यं तस्य यः तु अविज्ञानवान् भवति अर्थात यस्य बुद्धिः विवेकवती नास्ति यः विवेकं कर्तुं न शक्नोति किं योग्यं किम् अयोग्यम् इति विचारं कर्तुं न शक्नोति किं शुद्धं किम् अशुद्धम् इति विचारं कर्तुं न शक्नोति किं पवित्रं किम् अपवित्रम् इति विचारं कर्तुं न शक्नोति किम् इदानीं सुखकरं दृश्यते अन्ततो गत्वा महद्दुःखकरम् इत्यपि ज्ञातुं न शक्नोति एवं विचारहीना यदा बुद्धिः भवति तदा तादृशी बुद्धिः यस्य मम भवतः भवत्याः तस्य का गतिः भविष्यति का गतिः इत्युक्ते एतद् यत् मोक्षं बन्धन मुक्ततां यां वयमिच्छामः तत् प्राप्तुं न शक्यते तत् प्राप्तुं न शक्यते इत्युक्ते मैच ड्रॉ भवति न ड्रॉ न भवति अत्र प्राप्नोति निश्चयेन परन्तु मुक्तिं न प्राप्स्यति चेत् संसारगतिः तु भविष्यति एव अतः संसारं प्राप्नोति पुनः अधिकाधिकं संसारे गतिं करोति इत्यर्थः एवं सूचयितुम् अत्र किमुच्यते यस्तु अविज्ञानवान् भवति अर्थात यः जीवः स्व आत्मा इत्युक्ते कार्यकरण संघातः कार्यकरण युक्तः यः संघात सहितः यः आत्मा अस्ति सः आत्मा यदि अविज्ञानवान् भवति चेत् किं भवति तस्य कारणं बुद्धि यदि सम्यक् नास्ति एकं यदि सम्यक् नास्ति तर्हि अग्रे फॉल्ट भविष्यति पुनः अग्रे फॉल्ट भविष्यति पुनः अग्रे फॉल्ट भविष्यति अग्रे अग्रे गच्छति तत्कथमिति तदग्रे सूचयति अमनस्कः अमनस्कः इत्युक्ते अप्रग्रहीत मनस्कः इत्युक्ते मनसि यस्य प्रग्रहः नास्ति प्रग्रहः इत्युक्ते प्रकर्षेण ग्रहः प्रग्रहः इत्युक्ते सम्यक् ग्रहणम् कथंचिदपि मनः तस्मात् बहिर्गन्तुं न शक्नोति इत्यर्थः एवं प्रग्रहः कस्मिन् मनसि इत्युक्ते बुद्धिः यदि विवेकं करिष्यति विवेकवती भविष्यति तदा एवं मनसि नियन्त्रणं कर्तुं शक्नोति अन्यथा नैव यस्य पुत्रस्य पुत्र्याः वा माता पिता दौ योग्यौ भवतः तस्य पुत्राः पुत्र्यः वा सम्यक्तया जीवनस्य सर्वविधं व्यवहारं योग्यरीत्या पठितुं शक्नुतः एतदर्थमेव शास्त्रेषु उच्यते जननी प्रथमः गुरुः भवति माता प्रथमो गुरुः माता इत्युक्ते माता च पिता च इति अवधातव्यम् यत्र मातुः रोल् अस्ति तत्र माता यत्र पितुः रोल् अस्ति तत्र पिता माता पिता इति उक्ते सति गृहे ये केऽपि सदस्याः सन्ति तेषामपि रोल् भवति गृहे यदा एकः सदस्यः प्राप्यते इत्युक्ते एकस्य बालस्य यदा जन्म भवति तदा तस्य बालस्य संस्कार सिंचने उत्तरदायित्वं सर्वेषां सदस्यानां भवति अग्रजः चेत् अग्रजस्य अपि उत्तरदायित्वं तथैव पिता पितुः भ्रातरः सन्ति चेत् तेषामपि माता मातुः सम्बन्धिनः सन्ति तेषामपि गृहे ये केऽपि सन्ति
तेषां सर्वेषाम् उत्तरदायित्वं भवति, तेषां यत् अस्ति तदत्र दातव्यं भवति, तत् शिक्षणीयं भवति। एवं सर्वेभ्यः शिक्षणं प्राप्य बालः बाला वा यदा वर्धिष्यते तदा तत्र अग्रे गत्वा नियन्त्रणे नास्ति, वचनं न शृणोति, एवमस्ति, स्वच्छन्दतया व्यवहरति, ताः समस्याः न भवन्ति इति प्रत्यक्षमस्ति अस्माकं सर्वेषां। तथैव अत्रापि एतस्य इत्युक्ते मनसः इन्द्रियाणां माता बुद्धिरेव अस्ति। अतः बुद्धिः यथा स्वयं शिक्षिता अस्ति, संस्कारयुक्ता अस्ति, तथैव संस्कारं मनसः कृते इन्द्रियाणां कृते तथैव संस्कारं प्रदास्यति। तद्वत् एव अन्यथा यदि पति पत्नी द्वयोः मध्ये क्लेशः अस्ति, संस्कारः अस्ति चेदपि संस्कारप्रदाने अपि क्लेशः भविष्यति। द्वयोः मध्ये सामञ्जस्यं नास्ति, तस्य प्रभावः भविष्यति। तथैव अत्रापि अस्ति। यदि बुद्धिः मनः इत्यनयोः मध्ये सामञ्जस्यं नास्ति, क्लेशः अस्ति, पृथक् पृथक् गमनमस्ति, विवेकपूर्वकं न व्यवह्रियते, तदा समस्याः भविष्यन्ति। तद्वदेव अतः अमनस्कः इत्युक्ते अप्रगृहीतमनस्कः। अप्रगृहीतमनस्कः इत्युक्ते यस्य मनः बुद्धेः नियन्त्रणे नास्ति, बुद्धेः नियन्त्रणे नास्ति चेत् तस्य नियन्त्रणे अपि न भविष्यति। मम नियन्त्रणे अस्ति इत्युक्ते मम नियन्त्रणाय साधनं किमस्ति? बुद्धिः। बुद्धेः नियन्त्रणे मनः भवेत्। अतः बुद्धिद्वारा मनसः नियन्त्रणम् इति यस्य अस्ति सः एव कीदृशः भवति? विज्ञानवान् भवति। अन्यथा अविज्ञानवान् भवति, अमनस्कः भवति इत्यर्थः। अतः अमनस्कः इत्युक्ते अप्रगृहीतमनस्कः। तस्य सः एतस्मात् कारणात् एव यतः मनः नियन्त्रणे नास्ति। अग्रे पूर्वमन्त्रे अस्माभिः विचारितं मनः नियन्त्रणे नास्ति, नियन्त्रणे न तिष्ठति चेत् किं भवति? इन्द्रियाणि कुत्र गच्छन्ति? मनः यत्र नयति तत्र इन्द्रियाणि गच्छन्ति। अतः इन्द्रियाणि कुत्र गच्छेयुः? एतस्मिन् ग्रन्थे एव यमराजः उक्तवान् खलु इन्द्रियाणां विषये। कीदृशानि इन्द्रियाणि निर्मितानि ब्रह्मणा? अर्थात् विषयेषु सदा सर्वदा धावनं कुर्वन्ति। तस्मात् हिंसकानि जातानि सन्ति, हिंसकवृत्तियुक्तानि सन्ति इन्द्रियाणि। अस्तु, आहत्य इन्द्रियाणि यत्र तत्र कुत्र गमिष्यन्ति? यत्र मनः नयति। मनः कुत्र नयति? तस्य यत् रोचते। किमर्थम्? यतोहि विवेकपूर्वकं न व्यवहरति, तस्मात् अविवेकपूर्वकमपि व्यवहरति। अतः एक्सीडेंटली एव कदाचित् सम्यक् भवितुमर्हति, अन्यथा सदा सर्वदा असम्यक् एव भवति इति। एवं ततः एव तस्मात् कारणात् एव अशुचिः अर्थात् अयम् आत्मा कीदृशः अस्ति? अनात्मयुक्तः अस्ति। इत्युक्ते अनात्मनां सर्वे धर्माः तान् धर्मान् अधिकृत्य अहं सुखी दुखी, मम समीपे एतदस्ति एतद् नास्ति, एतदस्ति तस्य रक्षणं करिष्यामि, एतद् नास्ति तत् प्राप्स्यामि, तदर्थं प्रयासं करिष्यामि। आहत्य सर्वविध व्यवहारः
तस्मात् व्यवहारात् अथवा तस्य व्यवहारस्य कारणं किमस्ति? अशुचिः अपावित्रम् इत्युक्ते तादृश संस्काराणाम् आरोपणम्। ये संस्काराः आत्मनः न सन्ति। आत्मा स्वयं पूर्णः शुद्धः नित्यः बुद्धः मुक्तः, तस्य स्थाने सः अशुद्धः इत्युक्ते रागद्वेषयुक्तः असंस्कारहीनः अशुचिः इति तात्पर्यम्। अहं जन्म प्राप्तवान् अस्मि, मरणं प्राप्स्यामि, जन्म मरण युक्तः। एते सर्वेपि धर्माः अनात्म धर्माः सन्ति, न तु आत्म धर्माः। एतस्मात् कारणात् एव अशुचिता अपि तस्मिन् आगता अस्ति इत्यर्थः। ततः एव सः सदा अशुचिः। सदा अशुचिः इत्युक्ते यदा निद्रां करोति, निद्रा समये सुखेन निद्रितः अस्ति, परन्तु प्रातः यथा उत्तिष्ठति अनुक्षणं विचाराः एतत् करणीयं तत् करणीयम् एतत् करणीयं तत् करणीयं तत् गन्तव्यम्, एवं तान् विचारान् अधिकृत्य तस्य प्रवृत्तिः। अतः अशुचेः एव कारणमस्ति तादृशाः तादृशकर्मसु व्याप्तिः। अन्यथा आत्मस्वरूपावस्थानं भवति। आत्मस्वरूपावस्थानं, परन्तु आत्मस्वरूपावस्थानं प्राप्तुम् आत्मनः स्वरूपबोधः अपि आवश्यकः भवति। ततः एव अशुचिः सदैव। तस्मात् न सह रथी, अर्थात सह रथी रथस्वामी अहम भवान भवति इत्यर्थः। तत्पूर्वोक्तम अक्षरम, यत् पूर्वोक्तम पूर्वम तत्पदं प्राप्तुमिति अक्षरं पदं प्राप्तुमिति उक्तमस्ति। तत्पदम अथवा अग्रे यत् पदमिति उच्यते तदपि अवधातव्यम्। तत्पदं न आप्नोति। न आप्नोति इत्युक्ते न प्राप्नोति। न प्राप्नोति इत्युक्ते तेन सारथिना इत्युक्ते कार्यानस्य पृष्ठतः उपविष्टः अहम्। यदि मम ड्राइवर सम्यक् स्थानं न नयति चेत् अहं गन्तव्यं कथं प्राप्तुं शक्ष्यामि? तद्वदेव सः सारथी इत्युक्ते बुद्धिः। मम बुद्धिः यदि सम्यक् कार्यं न करिष्यति, सम्यक् व्यवहारं न करिष्यति, विवेकपूर्वकं विचारं न करिष्यति चेत् अहं मम अपेक्षितं प्राप्तुं न शक्ष्यामि इत्यर्थः। अतः सः रथी तत्पूर्वोक्तम् अक्षरं। किम् अक्षरं? यत् परं। यत् परम् इत्युक्ते परमात्मानं पदम्। यत् परमात्मानं पदमस्ति तत्पदं तेन सारथिना इत्युक्ते अविवेकिनी बुद्धिः इत्यस्मात् अविवेक बुद्धिमान् एषः अविवेकवान् सारथिः। तत्पदं तत्स्थानं सारथि द्वारा तत्पदम् इत्युक्ते अयं रथस्वामी अहं तत्पदं न प्राप्स्यामि इत्यर्थः। न प्राप्नोति तावदेव नास्ति। न केवलम् इत्युक्ते कैवल्यं न आप्नोति तावदेव न। तत्पदम् इत्युक्ते तत्पदं किं पदमस्ति? तत् कैवल्यपदम्। कैवल्यम् आत्मानं। तत् केवलस्य भावः कैवल्यम्। तत् कैवल्यम् आत्मानं न प्राप्नोति तावदेव न। पुनः पूर्वकृतानि कर्माणि तु तस्य सन्त्येव एतस्मिन् जन्मनि अपि एतस्मादेव सर्वत्र अनात्मसु एव प्रवृत्ति इति कारणात् अनात्मानम् एव प्राप्नोति इत्युक्ते जगत् एव प्राप्नोति, संसारम् एव प्राप्नोति। अतः संसारम् आप्नोति। संसारम् आप्नोति इत्युक्ते जन्म मरण लक्षणम् अधिगच्छति इत्यर्थः। जन्म मरण रूपं संसारं प्राप्नोति इति तात्पर्यमस्ति तस्य। एतस्य अर्थः स्पष्टतया अवगतः चेत् अग्रिम मंत्रस्य अर्थः शीघ्रतया अवगम्यते। अतः पुनः एतद् विपरीतं यदि
अहम भवान भवति विज्ञानवान इति अर्थात विवेक पूर्वक व्यवहारः अस्ति इत्युक्ते अस्माकं मोक्ष प्राप्तये कानिचन साधनानि उक्तानि खलु आत्मज्ञानाय कति साधनानि उक्तानि चत्वारि साधन चतुष्टयम् उक्तं खलु किं किं साधन चतुष्टयम् तत्र प्रथमं किं विवेकः ज्ञानित्यस्तु विवेक प्रथमं विवेकः अनन्तरं वैराग्यम् अनन्तरं आदि षट्क संपत्तिः अनन्तरं मुमुक्षुत्वम् न केवलं मोक्ष प्राप्ति मुमुक्षुत्वम् अर्थात दृढ़ इच्छा अत्र प्रथमं किमस्ति विवेकः विवेकः इत्युक्ते आत्म अनात्म विवेकः अतः आत्म अनात्म विवेकः इति एतमेव प्रथमम् अर्थम् इदानीं विज्ञानवान् यः अस्ति सः तस्य विज्ञानवतः सारथेः इत्युक्ते सारथेः यः रथस्वामी अस्ति अथवा यस्य रथस्य संचालनाय यः सारथिः अस्ति सः सारथी यं स्वामिनं यत्र नयति सः रथस्वामी तस्य फलसिद्धिः कथं भवति इति अग्रिम मंत्रद्वारा सूचयति मंत्रमुच्चारयामः यस्तु विज्ञानवान् भवति यस्तु विज्ञानवान् भवति समनस्कः सदा शुचिः समानसः सदा शुचिः स तु तत्पदमाप्नोति सततमाप्नोति यस्माद् भूयो न जायते यस्माद् भूयो न जायते यस्तु विज्ञानवान् भवति समनसः सदा शुचिः तत्पदमाप्नोति यस्मात् भूयो न जायते सरलमस्ति अस्माभिः गातुं शक्यते यः तु विज्ञानवान् भवति समनस्कः सदा शुचिः सः तु तत्पदम् आप्नोति यस्मात् भूयः न जायते अन्वयः अपि तथैव अस्ति यः तु विज्ञानवान् समनस्कः सदा शुचिः भवति सः तत्पदम् आप्नोति यस्मात् अर्थात यस्मात् यत् प्राप्तं तत्पदं प्राप्तं यस्मात् कारणात् तस्मात् कारणात् इत्यर्थः सः भूयः न जायते यस्माद् हेतोः तत्पदं प्राप्नोति तस्मात् भूयः न जायते इति सामान्यं भाष्यं पश्यामः अर्थः पदार्थः तु स्पष्टः एव अस्ति शब्दार्थः सर्वेषां स्पष्टः एव अस्ति तदेव अस्ति यस्तु द्वितीयः तृतीयः विज्ञानवान् विज्ञानवत् सारथ्युपेतः रथी विज्ञानवत् सारथ्युपेतः रथी एकं पदम् विद्वान् इत्येतत् युक्तमनाः समनस्कः सः ततः एव सदा शुचिः सः तु तत्पदमाप्नोति
तत्तु तदमाप्नोति यस्मात् आप्तपदात् अप्रच्युतः सन् भूयः पुनः न जायते संसारे भूयः न जायते संसारे यः तु इत्युक्ते इदानीं द्वितीयः पूर्वं प्रथमोक्तः कः यः अविज्ञानवान् इत्युक्ते यः स्वामी स्वयं कीदृशः अस्ति तस्य बुद्धिः तस्य नियन्त्रणे नास्ति बुद्धिविवेकपूर्वकं न व्यवहरति तादृशः सः तस्य विपरीतः एषः इत्युक्ते बुद्धिः कीदृशी अस्ति विवेकवती अस्ति विवेकवती बुद्धिः तस्याः बुद्धेः अयं स्वामी अस्ति अतः तादृश बुद्धियुक्तः एषः इत्यर्थः अपरः तदपेक्षया विपरीतः भिन्नः इत्यर्थः द्वितीयः कीदृशः विज्ञानवान् विज्ञानवान् इत्युक्ते विज्ञानवत् सारथ्युपेतः विज्ञानवत् इत्युक्ते सारथ्युपेतः प्रथमं सारथ्युपेतः सारथिना सह सारथिना उपेतः सारथ्युपेतः अर्थात सारथि सहितः अच्छा कीदृशः सारथि विज्ञानवत् अर्थात विज्ञानवान् सारथि इति विज्ञानवत् सारथिः सारथि कीदृशः अस्ति विज्ञानवान् अस्ति इत्युक्ते सारथि विज्ञानवान् इत्युक्ते पूर्विका बुद्धि इत्यर्थः विवेचन सामर्थ्यं यस्याः बुद्धिः अस्ति तादृशी बुद्धिः यस्य अस्ति सः किमुच्यते विज्ञानवान् सारथिः इति अतः विज्ञानवान् सारथिभेदः इत्यर्थः कः सः रथी तस्मिन् रथे उपविष्टः सः रथी इत्यर्थः रथी विद्वान् इति एतत् तस्य तात्पर्यं किम् इत्युक्ते विद्वान् एकेन पदेन किमुच्यते विद्वान् कः विद्वान् अहं भवान् भवति तस्मिन् विषये आत्म अनात्म विवेक विषये सम्यक् ज्ञानमस्ति किम् अयम् आत्मा सर्वमन्यत अनात्मा इति आत्मा इति यदेकं सत्यमिति एतादृशं यदि ज्ञानम् अस्ति तर्हि तस्य पुनः संसारस्य प्राप्तिः न भविष्यति तदेव सूचयति विज्ञानवत्सारथ्युपेतः रथी इत्युक्ते यः तु विद्वान् अस्ति इत्यर्थः एकेन पदेन किं वक्तुं शक्यते यः तु विद्वान् अस्ति सः यदि विद्वान् अस्ति इत्युक्ते बुद्धिः तस्य तथा अस्ति एवं चेत् मनः स्वच्छन्दतया न व्यवहरेत् बुद्धेः नियन्त्रणे मनः भविष्यति अतः सः कीदृशः भविष्यति युक्तमनः भविष्यति युक्तं मनः यस्य सः युक्तमनः अर्थात समनस्तः मनसहितः इति सः ततः एव एतस्मात् कारणात् इदानीम् एक अनन्तरम् एकं वयं द्रष्टुं शक्नुमः कथमस्ति यदि बुद्धिः विवेकवती अस्ति तर्हि मनः नियन्त्रणे अस्ति यदि मनः नियन्त्रणे अस्ति तर्हि इन्द्रियाणि तदनुकूलं कार्यं करिष्यन्ति यदि इन्द्रियाणि तदनुकूलं कार्यं करिष्यन्ति इत्युक्ते विषयाणां ग्रहणं तथा एव संसार विषयं प्रति आसक्तिः न भविष्यति केवलम् आत्मानम् अवबोद्धुमेव प्रयासः एवं चेत् तस्य गतिः प्राप्तिः ब्रह्मपद प्राप्तिः आत्मपद प्राप्तिः निश्चयेन
भवत्येव तस्य इत्युक्ते कस्य यः एवं मुमुक्षुः अस्ति साधकः सः तस्य इत्यर्थः। अतः एवं चेत् सः ततः एव सदा शुचिः। शुचिः इत्युक्ते पवित्रः। पवित्रः इत्युक्ते मलदोषरहितः रागद्वेषादिरहितः। अतः अस्माभिः वारं वारं सूच्यते प्रथमं विषयस्य ज्ञानं प्राप्तव्यं भवति, अनन्तरं तद् ज्ञानं शुद्धं करणीयं भवति। शुद्धम् इत्युक्ते तदा आत्म अनात्म युक्तं तत्र भवति। वारं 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 अनात्मनः संस्कारेण तत्र तस्य शुद्धिः व्यवहारेण आगच्छति। संदेहः भवति इत्यर्थः, संशयः भवति। अतः संशयनिवृत्त्यर्थं चिन्तनं करणीयं भवति, मननं करणीयं भवति। पुनः संशयनिवृत्तिः तु जाता, परन्तु अहं स्त्री इति स्वभावः न गच्छति, अहं पुरुषः इति स्वभावः न गच्छति। अतः स्वभावः एव किमुच्यते तदेव अस्ति विपरीतवर्तनम् अर्थात् विपर्ययः। आत्मा स्त्री नास्ति तथापि अहं स्त्री इति चिन्तनं व्यवहारः इत्येव अस्ति विपर्ययः। एवं सर्वेपि संस्काराः सन्ति यादृशमपि सर्वं जगतः। अतः विपर्यय निवारणाय विपर्ययः एव मलदोषः इति उच्यते। अर्थात् विपर्य अन्येपि मलदोषाः सन्ति, परन्तु विपर्यय दोषः सूक्ष्म मलः इति उच्यते। अतः एतत् सर्वं तस्य अशुचिता इति उच्यते। परन्तु यदि विवेकपूर्वकं व्यवहरति तस्मात् अशुचिता अपावित्र्यं मलदोषादिकं सर्वं तस्य निरस्यति। एवं चेत् शुद्धान्तःकरणः सन् आत्मचिन्तनेन आत्मज्ञानेन तत्पदम् आप्नोति। तत्पदम् अर्थात् तद् विष्णुपदं तदात्मपदं प्राप्नोति। यस्मात् इत्युक्ते एकवारं प्राप्तवान् पुनः तस्मात् प्राप्ति कारणात् तत्पदात् अप्रच्युतः भवति। अर्थात् तस्मात् तस्य प्रच्युतिः नास्ति। प्रच्युतिः नास्ति इत्युक्ते पुनः संसारे जन्म मरणं तस्य न भवति, न प्राप्यते इत्यर्थः। पुनः संसारे न जायते। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरि ओम श्री गुरुभ्यो नमः। हरि ओम। धन्यवाद स्वामी। धन्यवाद स्वामी जी। नमस्ते स्वामी जी। धन्यवाद स्वामी जी। धन्यवाद स्वामी जी। स्वामीजी एतत् विपर्ययः सम्यक् न अवगतः स्वामीजी। पुनः किञ्चित् तद् विषये किञ्चित् वदति वा? कः किं पुनः? विपर्ययः यदा भवन्तः उक्तवन्तः तत् सम्यक् न अवगतम्। विपर्ययः इत्युक्ते विपरीतबोधः। उदाहरणं यथा आत्मा तु न स्त्री अस्ति न च पुरुषः अस्ति। अतः आत्मा केवलं पुरुषः भवति चेत् केवलं पुल्लिङ्गे इति उक्तं भवेत्, स्त्री भवति चेत् स्त्रीलिङ्गे इति उक्तं भवति। अतः आत्मनः किमपि लिङ्गं नास्ति। अतः पुल्लिङ्गे अपि उच्यते, स्त्रीलिङ्गे अपि उच्यते, नपुंसकलिङ्गे अपि उच्यते। यथा ब्रह्म नपुंसकलिङ्गं, चेतनः पुल्लिङ्गे, चितिः स्त्रीलिङ्गे, आत्मा पुल्लिङ्गे। एवं कथमपि वक्तुं शक्यते, परन्तु व्यवहारार्थमेव लिङ्गनिदर्शनमस्ति।
अन्यथा आत्मनः किमपि लिंगं नास्ति इति आत्मस्वरूपम् अस्ति। यदि अहं ब्रह्म इति बोधः अस्ति तर्हि अहं स्त्री इति बोधः भवितुमर्हति? न। परन्तु भवति। सत्यं। तदेव अस्ति विपर्ययः। अर्थात स्वरूप दृष्ट्या स्वरूप अपेक्षया विपरीत बोधः। अतः विपरीत बोध कारणात् एव यावदपि ब्रह्म ज्ञानं भवति परन्तु जगति यदि अस्ति तर्हि एकक्षणस्य कृते अपि दुःखं भवितुमर्हति। यथा उपविष्टः अस्ति सुखेन परन्तु केनापि उक्तम् अद्य भवतः अथवा भवत्याः अमुकस्य सद् स्वर्गवासः अभवत् इति श्रुतं चेत् किञ्चित् सः बहु उत्तमः उत्तमा वा इति किञ्चित् कालं भवति। किञ्चित् कालम् अनन्तरं पुनः आरम्भे स्वामी दयानन्द स्वामिनः वदन्ति यदा एवं न्यूस् आगच्छति तदा वाट् इति आगच्छति अनन्तरं सो वाट् तत्तु किञ्चित् कालं यदा आगच्छति तत् किमुच्यते? तदेव अस्ति विपर्यय वृत्तिः विपरीतबोधः। अर्थात् आत्मानम् अधिकृत्य एतत्तु तादृशम् उदाहरणमस्ति। जगतः सर्वव्यवहाराः विपरीतबोधात् एव भवन्ति विपरीतबोधकारणेन एव भवन्ति सर्वेपि व्यवहाराः। अतः तदेव उच्यते विपर्ययः। तस्मात् ध्यान समये मूलतः अत्रैव समस्याः भवन्ति। आत्म अनात्म विषये सम्यक् बुद्धिः जाता। ब्रह्म इति किं सम्यक् निर्धारणम् अभवत्। इदानीं संशयः नास्ति। तथापि ध्याने किं भवति? मनः कुत्रचित् गच्छति किञ्चन विचारः आगच्छति किमपि करणीयमिति आगच्छति केन किमपि उक्तमिति स्मर्यते। एकवारं स्पष्टमस्ति चेत् किमर्थं स्मरणं किमर्थं तद्विषयः सः विषयः न भवेत् एव खलु परन्तु आगच्छति। अतः वारं वारं तदेव जगतः ये विचाराः आगच्छन्ति तदेव विपर्यय दोषः इति उच्यते। अस्तु अधुना महोदय इदानीं कर्मविषये सकर्म कुकर्म अकर्म इति भवति किल। यत् सत्कर्म तद् करणीयम् इति भवति, यद् दुष्कर्म तद् न करणीयं, यद् करणीयं तद् न कुर्मः चेत् तद् अकर्म इति भवति। अस्माकं करणीयानि इति कर्तव्यानि सन्ति। अनन्तरं चिन्तयामः। किञ्चित् दीर्घं वक्तव्यं भवति न चेत् एवं किञ्चित् शृणोति भगवद्गीतायां विषयाः भवन्ति आगच्छन्ति स्पष्टः। अस्तु महोदय, धन्यवादः। तर्हि मिलामः। प्रणाम स्वामीजी, शुभदिनम्। ओम ओम नारायण। नमः।